अथ षट्सप्ततितमोऽध्यायः। शिव उवाच। अयोध्यानगरे देवी कायस्थो वसति प्रिये। रामदास इति ख्यातस्तस्य पत्नी तु देविका। विष्णुभक्तिरतो नित्यम् ब्राह्मणस्य च सेवकः। भार्या पतिव्रता तस्य पतिसेवासु तत्परा। भाग्यवान् सर्ववस्तूनां विक्रेता गजवाजिनाम्। तस्य मित्रं भवेद् विप्रो ब्राह्मणो वेदपारगः। आगतो वै गृहे तस्य प्रेम्णा मित्रस्य भामिनी। चातुर्मास्ये स्थितस्तत्र स्वर्णं शतफलं तदा। कायस्थस्य गृहे तेन स्थापितं ब्राह्मणेन वै। वाराणस्यां गतो देवी स्नानार्थं वै द्विजोत्तमः। शरीरं त्यक्तवांस्तत्र ब्रह्मचारी द्विजस्तदा। ततो बहुतिथे काले कायस्थस्य दरिद्रता। तद्धनं ब्राह्मणस्यैव भुक्तं तेन वरानने। पुनर्वै मरणं देवी कायस्थो भार्यया सह। अयोध्यायां ततो देवी तयोः स्वर्गो ह्यजायत। 90 वर्षसहस्राणां ब्रह्मलोके वरानने। भुक्तं सौख्यमनेकं तु देवानामपि दुर्लभम्। ततः पुण्यक्षये जाते मर्त्यलोके सुरेश्वरी। तत्पापेनाभवद्देवी कन्यापुत्रप्ररोधनम्। अस्य पापस्य वै शान्तिं शृणु मे परमेश्वरी। प्रायश्चित्तं सुरश्रेष्ठ पूर्वजन्मसमुद्भवम्। गृहवित्तषडंशेन ततो दानं प्रकल्पयेत्। गायत्री त्रयम्बकाभ्यां च जातवेदेन चानघे। जपं वै कारयामास प्रतिमन्त्रं दशायुतम्। ततो होमं दशांशेन तर्पणं मार्जनं तथा। फलं दशसुवर्णेन ब्राह्मणस्य तदाकृतिम्। पूजयित्वा यथा न्यायं ब्राह्मणाय ततो ददेत्। ततो गां कपिलां दद्यात् स्वर्णवस्त्रविभूषिताम्। वृषमेकं वरारोहे दशवर्णां ददेत् पुनः। एवं कृतेन सन्देहो वंशमस्य भवेत् खलु। रोगशरीरजन्यं वै तस्य नाशः प्रजायते। काकवन्ध्या लभेत् पुत्रं मृतवत्सा ततः प्रिये। चिरञ्जीविसुतं चैव नात्र कार्या विचारणा। इति षट्सप्ततितमोऽध्यायः।